श्रीगणेशमहिम्नस्तोत्रम्। श्रीगणेशाय नमः। अनिर्वाच्यं रूपं स्तवननिकरो यत्र गलितस्तथा वक्ष्ये स्तोत्रं प्रथमपुरुषस्यात्र महतः। यतो जातं विश्वं स्थितमपि सदा यत्र विलयः स कीदृग्गैर्वाणस्तु निगमनुतः श्रीगणपतिः। गणेशं गणेशाश्चिवमिति च शैवाश्च विबुधा रविं सौराविष्णुं प्रथमपुरुषं विष्णुभजकाः। वदन्त्येकं शाक्ता जगदुदयमूलां परशिवां न जाने किं तस्मै नमः इति परं ब्रह्म सकलम्। तथेशं योगज्ञा गणपतिमिमं कर्म निखिलम् समीमांसा वेदान्ति न इति परं ब्रह्म सकलम्। अजां सांख्यो ब्रूते सकलगुणरूपाञ्च सततम् प्रकर्तारन्यायस्त्वथ जगति बौद्धाधियमिति। कथं ज्ञेयो बुद्धेः परतरयं वाक्यसरणिर्यथाधीर्यस्य स्यात् स च तदनुरूपो गणपतिः। महत्कृत्यं तस्य स्वयमपि महान् सूक्ष्ममणुवध्वनिर्ज्योतिर्बिन्दुर्गगनसदृशः किञ्च सदसत्। अनेकास्योपाराक्षिकरचरणोऽनन्तहृदयस्तथा नानारूपो विविधवदनः श्रीगणपतिः। अनन्ताह्वश्चक्त्या विविधगुणकर्मैकसमये त्वसङ्ख्यातानन्ताभिमतफलदोऽनेकविषये। न यस्यान्तो मध्यो न च भवति चादिः सुमहता मलिप्तः कृत्वेत्थं सकलमपि खंवत् स च पृथक्। स्मृतस्तं स्मर्तॄणां सकलहृदयस्थः प्रियकरो नमस्तस्मै देवाय सकलसुवन्द्याय महते। गणेशाद्यं बीजं दहनवनिता पल्लवयुतं अनुश्चैकार्णोऽयं प्रणवसहितो भीष्टफलदः। स बिन्दुश्चाङ्गाद्याङ्गणकऋषि छन्दोऽस्य च निचृतः स देवः प्राग्बीजं विपदपि च शक्तिर्जपकृताम्। गकारो हेरम्बः सगुण इति पुंनिर्गुणमयो द्विधाप्येको जातः प्रकृतिपुरुषो ब्रह्मा हि गणः। सचेषश्चोत्पत्तिस्थितिलयकरोऽयं प्रथमको यतो भूतं भव्यं भवति पतिरीशो गणपतिः। गकारः कण्ठोर्ध्वं गजमुखसमो मर्त्यसदृशो नकारः कण्ठाधो जठरसदृशाकार इति च। अधोभावः कट्याञ्चरण इति हीशोऽस्य च तनुर्विभातीत्थन्नाम त्रिभुवनसमं भूर्भुवः सुवः। गणेशेतीत्यर्णात्मकमपि वरन्नाम सुखदं सकृत्प्रोच्चैरुच्चारितमिति नृभिः पावनकरम्। गणेशस्यैकस्य प्रतिजपकरस्यास्य सुकृतं न विज्ञातो नाम्नः सकलमहिमा कीदृशविधः। गणेशेत्याह्वं यः प्रवदति मुहुस्तस्य पुरतः प्रपश्चंस्तद्वक्त्रं स्वयमपि गणस्तिष्ठति तदा। स्वरूपस्य ज्ञानं त्वमुक इति नाम्नास्य भवति प्रबोधस्तुप्तस्य त्वखिलमिह सामर्थ्यममुना। गणेशो विश्वेऽस्मिन् स्थित इह च विश्वं गणपतौ गणेशो यत्रास्ते धृतिमतिरमैश्वर्यमखिलम्। समुक्तं नामैकं गणपतिपदं मङ्गलमयं तदेकास्ये दृष्टे सकलविबुधास्ये क्षणसमम्। बहुक्लेशैर्व्याप्तस्मृत उत गणेशे च हृदये क्षणक्लेशान् मुक्तो भवति सहसा त्वभ्रचयवत्। वने विद्यारम्भे युधिरिपुभये कुत्र गमने प्रवेशे प्राणान्ते गणपतिपदं चाशु विशति।
गणाध्यक्षो ज्येष्ठः कपिल अपरो मङ्गलनिधिर्दयालुर्हेरम्बो वरद इति चिन्तामणिरजः वरानीशोडुण्ढिर्गजवदननामा शिवसुतो मयूरेशो गौरीतनय इति नामानि पठति महेशोऽयं विष्णुः स कविरविरिन्दुः कमलजः क्षितिस्थोऽयं वह्निः श्वसन इति खं त्वद्रिरुदधिः कुजस्तारः शुक्रो गुरुरुडुबुधो गुश्च धनदो यमः पाशीकाव्यः शनिरखिलरूपो गणपतिः मुखं वह्निः पादौ हरिरपि विधाता प्रजननं रविर्नेत्रे चन्द्रो हृदयमपि कामोऽस्य मदनः करौ शक्रः कट्यामवनिरुदरं भाति दशनं गणेशस्यासन् वै क्रतुमयवपुश्चैव सकलम् अनर्घ्यालङ्कारैररुणवसनैर्भूषिततनुः करीन्द्रास्य सिंहासनमुपगतो भाति बुधराट् स्मितास्यात्तन्मध्येऽप्युदितरविबिम्बोपमरुचिर्स्थिता सिद्धिर्वामे मतिरितरगा चामरकरा समन्तात्तस्यासन् प्रवरमुनिसिद्धास्तुरगणा प्रशंसन्तीत्यग्रे विविधनुतिभिः साञ्जलिपुटाः बिडौजाद्यैर्ब्रह्मादिभिरनुवृतो भक्तनिकरैर्गणक्रीडामोदप्रमदविकटाद्यै सहचरैः वशित्वाद्यष्टाष्टादशदिगखिलाल्लोलमनुवाग्धृतिः पादुः खङ्गोञ्जनरसबलाः सिद्धय इमाः सदा पृष्ठे तिष्ठेत्यनिमिषदृशस्तन्मुखलया गणेशं सेवन्तेऽप्यनिनिकटसोपायनकराः मृगाङ्कास्यारम्भा प्रभृतिगणिका यस्य पुरतः सुसङ्गीतं कुर्वन्त्यपि कुतकगन्धर्वसहिताः मुदः पारो नात्रेत्यनुपमपदे दौर्विगलिता स्थिरं जातं चित्तं चरणमवलोक्यास्य विमलम् हरेणायन्ध्यातस्त्रिपुरमथने चासुरवधे गणेशः पार्वत्या बलिविजयकालेऽपि हरिणा विधात्रा संसृष्टा पुरगपतिना क्षोणिधरणे नरैः सिद्धौ मुक्तौ त्रिभुवनजये पुष्पधनुषा अयं सुप्रसादे सुर इव निजानदभुवने महान् श्रीमानाद्यो लघुतरगृहे रङ्कसदृशः शिवद्वारे द्वास्थो नृप इव सदा भूपतिगृहे स्थितो भूत्वोमाङ्के शिशुगणपतिर्लालनपरः अमुष्मिन् सन्तुष्टे गजवदनगे वापि विबुधे ततस्थे सन्तुष्टास्त्रिभुवनगतास्युर्बुधगणाः दयालुर्हेरम्बो न च भवति अस्मिंश्च पुरुषे वृथा सर्वन्तस्य प्रजननमतः सान्द्रतमसि वरेण्यो भ्रूशुण्डिभृगुगुरुकुजामुद्गलमुखा ह्यपारास्तद्भक्ता जपहवनपूजास्तुतिपराः गणेशोऽयं भक्तप्रिय इति च सर्वत्र गदितं विभक्तिर्यत्रास्ते स्वयमपि सदा तिष्ठति गणः मृदः काश्चिद्धातोश्छदविलिखिता वापि दृशदस्मृता व्याजान्मूर्तिः पथि यदि बहिर्येन सहसा अशुद्धोद्धाद्द्रष्टा प्रवदति तदाह्वां गणपते श्रुता शुद्धो मर्त्यो भवति दुरिताद्विस्मयगिति बहिर्द्वारस्योर्ध्वं गजवदनवर्ष्मै धनमयं प्रशस्तं वा कृत्वा विविधकुशलैस्तत्र निहतम् प्रभावात्तन्मूर्त्या भवति सदनं मङ्गलमयं विलोक्यानन्दस्तां भवति जगतो विस्मय इति
सिते भाद्रे मासे प्रतिशरदि मध्याह्नसमये मृते मूर्तिं कृत्वा गणपतितिथौ ढुण्डिसदृशीम् समर्चन्त्युत्साहः प्रभवति महान् सर्वसदने विलोक्यानन्दस्ताम् प्रभवति नृणां विस्मय इति तथा ह्येकश्लोको वरयति महिम्नो गणपतेः कथं स श्लोकेऽस्मिन् स्तुन इति भवेत् सम्प्रपठिते स्मृतन्नामास्यैकं सकृदिदमनन्ताह्वयसमं यतो यस्यैकस्य स्तवनसदृशं नान्यदपरम् गजवदन विभो यद्वर्णितं वैभवन्ते त्विह जनुषि ममेत्तं चारु तद्दर्शयाशु त्वमसि च करुणायाः सागरः कृत्स्नदाताप्यतितव भृतकोऽहं सर्वदा चिन्तकोऽस्मि सुस्तोत्रं प्रपठतु नित्यमेतदेवं स्वानन्दं प्रतिगमनेऽप्ययं सुमार्गः सञ्चिन्त्यं स्वमनसि तत्पदारविन्दं स्थाप्याग्रे स्तवनफलं नतिः करिष्ये गणेशदेवस्य माहात्म्यमेतद्यः श्रावयेद्वापि पठेच्छदस्य क्लेशालयं यान्ति लभेच्छ शीघ्रं स्त्रीपुत्रविद्यार्थगृहं च मुक्तिम् इति श्रीपुष्पदन्तविरचितं श्रीगणेशमहिम्नस्तोत्रं सम्पूर्णम्।